ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तस्त्रीलिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। द्वितीयपाठे सर्वादौ तत्र अस्माभिः सूत्रं पठितं सर्वनाम्नः स्यात् ह्रस्वश्च इति। तत्र आवन्तात् सर्वनाम्नः परस्य ङितः स्याट् इति आगमः भवति। आप् च यः वर्तते तस्य ह्रस्वः इति अस्य सूत्रस्य अर्थः दृष्टः। तत्र इदमपि उक्तं यत् अयं याटः अपवादः भवति। अतः चतुर्थी विभक्तेः एकवचने ङे इत्यस्य स्याटि सति अर्थात् स्याडागमे सति वृद्धौ च सत्यां सर्वस्यै इति रूपं साधितं। तथा पञ्चम्यां सर्वस्याः षष्ठ्यां सर्वस्याः इति रूपद्वयम् इतोपि साधितं। सप्तम्यां षष्ठी बहुवचने तत्र उक्तं यत् एकादेशस्य पूर्वान्तत्वेन ग्रहणात् आमिसर्वनाम्नः इति सुटु नाम आमिसर्वनाम्नः सुट् इत्यनेन सुडागमः भवति इति तत्र उक्तम्। समीचीनम्। अपि च तत्र सर्वनामत्वमपि अत्र लिङ्गविशिष्टपरिभाषया सम्भवति इति च तत्र उक्तम्। सर्वासाम् इति रूपं सिद्धम्। ततः सर्वस्यां सर्वयोः सर्वासु इति इमानि मूले प्रदत्तानि रूपाणि तु साधितानि एव, परन्तु विभक्तिषु इतरवचनेषु चापि अस्माभिः तत्र रूपाणां सिद्धिः कृता। ततः तत्र मूले एव उक्तं यद् विश्वादयः अपि अन्येपि आवन्ताः शब्दाः सर्वादिगणे पठिताः ते शब्दाः सर्वा इति शब्दवदेव अस्माभिः साधयितुं शक्यन्ते इति। समीचीनं। ततः तत्र अग्रे सूत्रम् अस्माभिः आरब्धं वर्तते। तस्य सूत्रस्य कश्चन भागः अस्माभिः पठितः, कश्चन च भागः पठनीयः वर्तते। तत्र विभाषादिक्समासे बहुव्रीहौ इत्यस्य अर्थः दृष्टः। अत्र सर्वनामता न स्यात्। अत्र नाम क्व इति चेत् तत्र बहुव्रीहिसमासे बहुव्रीहौ अपि दिक्समासः यः वर्तते, दिक्समासबहुव्रीहिः यः वर्तते, तत्र विकल्पेन सर्वनामसंज्ञा भवति इति सूत्रस्य अर्थः दृष्टः। तत्र उत्तरपूर्वस्यै उत्तरपूर्वायै इति उदाहरणद्वयम् अस्माभिः दृष्टम्। किञ्च तत्र वस्तुतः उत्तरस्याश्च पूर्वस्याश्च दिशोः यदन्तरालं तदन्तरालम् उत्तरपूर्वा इत्युच्यते, नाम स्त्रीलिङ्गे उच्यते। तत्र पूर्वा इत्यस्य सर्वनामसंज्ञायाः विकल्पः भवति। अपि च पूर्वपदत्वेन यत् तत्र प्रयुक्तम् उत्तरा इति शब्दः तस्य सर्वनाम्नः वृत्तिमात्रपुंगवभावः इति एतेन वार्तिकेन इति एतस्मिन् नाम एतेन वार्तिकेन तस्य पुंगवभावः उच्यते। समीचीनम्।
तर्हि एतेन पुंवदभावः यस्मिन् पक्षे सर्वनामसंज्ञा वर्तते तस्मिन् पक्षे एव कर्तुं शक्यते खलु। यस्मिन् पक्षे उत्तरा पूर्वा इत्यनयोः द्वयोः पदयोः सर्वनामसंज्ञा नास्ति तत्र सर्वनाम्नो वृत्तिमात्रे पुंवदभावः इत्यनेन पुंवदभावः कथं वक्तुं शक्यः इति जिज्ञासायां तत्र उक्तं यत् सर्वनाम्नो वृत्तिमात्रे पुंवदभावः इत्यत्र सर्वनाम नाम इति वार्तिकस्य अपेक्षया सर्वनाम्नः वृत्तौ पुंवदभावः इत्येव वचनं खलु कर्तुं शक्यते वा न वा। मात्रग्रहणं कुतः इति चेत् सर्वनाम्नः वृत्तिमात्रे पुंवदभावः इति चेत् मात्रग्रहणसामर्थ्यात् तत्र सर्वनामशब्दः कश्चन यदि कारणान्तरेण प्रकारान्तरेण वा असर्वनामत्वं प्राप्तवान् वर्तते यदि शब्दः तर्हि तस्य शब्दस्यापि पुंवदभावः भवतु इति एतदर्थं सर्वनाम्नः वृत्तिमात्रे पुंवदभावः इत्यत्र मात्रग्रहणं कृतं वर्तते इति भावः इति तत्र उक्तं। समीचीनम्। एते विचाराः गतपाठस्य अन्ते अस्माभिः श्रुताः पठिताः। गतपाठस्य अन्ते इत्थं पङ्क्तिः आसीत् सर्वनाम्नो वृत्तिमात्रे पुंवदभावः इति मात्रग्रहणात् सम्प्रति असर्वनामत्वेऽपि पूर्वपदस्य पुंवत्वम् इति। समीचीनम्। एवञ्च गतपाठे सूत्रस्य अर्थः सूत्रस्य उदाहरणं च अस्माभिः दृष्टं। समीचीनम्। सूत्रे इदानीं प्रत्युदाहरणचर्चा अग्रे करिष्यते, अतः तत् प्रत्युदाहरणविचारादेव अस्माभिः अग्रिमस्य पाठस्यापि आरम्भः भवति। एवञ्च तत्र अजन्तस्त्रीलिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः आरब्धः भवति। समीचीनम्। तत्र अग्रे कथयति व्याख्याता, नाम मूले पङ्क्तिः उक्ता खलु इतः आरभ्य कुतः दिङ्नामान्यन्तराले इति प्रतिदोक्तस्य दिक्समासस्य ग्रहणान्नेह योत्तरा सा पूर्वा यस्याः उन्मुग्धायाः तस्यै उत्तरपूर्वायै। समीचीनम्। इत्यस्याः अत्र प्रत्युदाहरणमत्र वर्तते। अत्र प्रत्युदाहरणस्य बोधनं सम्यक्तया भवतु इति एतदर्थं तत्र कथयन्नस्ति, व्याख्याता आरम्भं कुर्वन्नस्ति। पश्यन्तु, ननु उत्तरा दिगिति मता मोहवशात् पूर्वा दिक् यस्याः नाम काचित् वर्तते, सा काचित् भ्रमवशात् मोहवशात् नाम भ्रमवशात् तत्र या पूर्वा दिक् अस्ति, वस्तुतः या पूर्वा दिक् वर्तते ताम् उत्तरां मतवती, एषा उत्तरा दिक् अस्ति इति चिन्तितवती, तस्याः भ्रमः जातः। आकाशे मेघः स्युः अथवा नूतने स्थले आगता स्यात् अथवा गृहात् किञ्चित् दूरं गतवती, तत्र गत्वा का दिक् एषा इति चेत् सा दिक् तु वस्तुतः उत्तरा, परन्तु सा भ्रमवशात् एवमेव एषा पूर्वा दिक् अस्ति इति चिन्तितवती, अमार्गं गतवती, अर्थात् गन्तव्यमासीत् उत्तरदिशं प्रति, गतवती पूर्वदिशं प्रति। तदेव अत्र कथयति, नाम अग्रे प्रत्युदाहरणं यत् साधनीयम् उत्तरपूर्वायै इति बहुव्रीहि समासस्थं यदुदाहरणं साधनीयं तस्य उदाहरणस्य अवगमनं कारयन्नस्ति व्याख्याता। कथयति, ननु उत्तरादिगिति मता मोहवशात् पूर्वादिगयस्याः, बहुव्रीहेः विग्रहः अयम्, उत्तरा मता पूर्वा यस्याः सा उत्तरपूर्वा इति स्पष्टतार्थम् एतावान् दीर्घः विग्रहः अत्र उक्तः वर्तते। वस्तुतः उत्तरा पूर्वा यस्याः एतावानेव विग्रहः अत्र बहुव्रीहौ भवति इति चिन्तनीयम्।
नाम उत्तरा पूर्वा यस्याः नाम भ्रमवशात् मोहवशात् या तत्र उत्तरां दिशं पूर्वदिशं तत्र अवगतवती अस्ति भ्रमवशात् मोहवशात्। कथयति यस्याः सा उत्तरपूर्वा भवति। बहुव्रीहिः वर्तते। केन बहुव्रीहिः कथयति अनेकमन्यपदार्थे इति बहुव्रीहिः इत्यनेन अत्र बहुव्रीहिः समासः भवति। यथा पीतम् अम्बरं यस्य सः पीताम्बरः, तत्र भ्रमादिकं नास्ति, अत्र भ्रमादिकं वर्तते, तथापि बहुव्रीहेः विवक्षा वर्तते इति कृत्वा तेन सूत्रेण बहुव्रीहिः अत्र भवति। समीचीनम्। अत्रैव अवधानं कर्तव्यम्। अत्र बहुव्रीहिः इति समासः अनेकमन्यपदार्थे इत्यनेन, न तु दिङ्नामान्यन्तराले इत्यनेन। दिङ्नामान्यन्तराले इत्यनेन समासः बहुव्रीहिः यदि कर्तव्यः तर्हि तस्य निमित्तानि भिन्नानि। अत्र तु बहुव्रीहिः प्रकारान्तरेण प्राप्यमाणः वर्तते। तत्र तु अन्तरालः अपेक्षितः। अत्र अन्तरालविवक्षा नास्ति, न च अन्तरालस्थितिः अत्र वर्तते। अतः अनेकमन्यपदार्थे इत्यनेन अत्र समासः विधीयते। अपि च बहुव्रीहौ द्वित्राणि सूत्राणि। अनेकमन्यपदार्थे दिङ्नामान्यन्तराले तत्र तेनेदमिति स्वरूपे तेन सहे तुल्ययोगे इति 4 सूत्राणि तत्र पठ्यन्ते बहुव्रीहौ समासविधायकानि। तेषु सूत्रद्वयस्य अत्र चर्चा क्रियमाणा वर्तते। समीचीनम्। अतः तत्र उक्तम् अनेकमन्यपदार्थे इति बहुव्रीहिः, नाम तेन अत्र बहुव्रीहिः समासो भवति इति भावः। समीचीनं। कथयति अत्रापि दिक् शब्दघटितसमासत्वात्, नाम बहुव्रीहिः अस्ति सत्यम्, अन्तरालार्थः नास्ति, अन्यः अर्थः वर्तते, पदार्थप्रधानत्वम् अत्र अस्ति, काचित् अस्ति, सा भ्रान्ता वर्तते, दिग्भ्रान्ता वर्तते। तत्र उत्तरां दिशं पूर्वदिशम् इति मतवती वर्तते। उत्तरादिति मता मोहवशात् पूर्वा, नाम उत्तरायादिकं वर्तते, तां पूर्वां दिशं मतवती वर्तते। अतः तादृशी एषा उत्तरपूर्वा काचित् वर्तते। कथयति अत्र, तर्हि तत्र कथयति अत्रापि दिक्शब्दघटितसमासत्वात्, नाम बहुव्रीहिः एव अस्ति, अपि च दिग्वाचकयोः एव अत्र समासः वर्तते। दिग्वाचकयोः उत्तरापूर्वा इत्यनयोः शब्दयोः एव अत्र समासः वर्तते। अत्रापि उत्तरा इति पूर्वपदस्य सर्वनाम्नः वृत्तिमात्रपुंबुधभावः इत्यनेन पुंबुधभावः अस्ति। समीचीनम्। कथयति दिक्शब्दघटितसमासत्वात् सर्वनामता विकल्पे, नाम सर्वनामसंज्ञायाः विकल्पः स्यात्। यतः दिक्समासः दृश्यमानः वर्तते अत्र, यतः पूर्वोत्तरपदे दिग्वाचके स्तः, अतः। समीचीनं। कथयति उत्तरपूर्वस्यै उत्तरपूर्वायै इति रूपद्वयं स्यात्। समीचीनम्। उत्तरपूर्वस्य इति एकं रूपं स्यात्, उत्तरपूर्वायै इति च अन्यद् रूपं तत्र स्यात्। इत्येवं रीत्या द्वे रूपे अत्र स्याताम्, परन्तु रूपं तु अपेक्षितम् उत्तरपूर्वायै इत्येव। उत्तरपूर्वस्यै इति सर्वनामसंज्ञायुक्तः प्रयोगः अत्र नापेक्षितः। कथयति स्याडागमस्तु नेष्यते। यतः सर्वनामसंज्ञाश्रितः खलु स्याट्। स्याट् यदि स्यात् तर्हि उत्तरपूर्वस्यै इति रूपं स्यात्, सर्वस्यै इतिवत्। तत्तु नापेक्षितं। रूपमपेक्षितम् उत्तरपूर्वायै इत्येव। कथयति तत्राह, नाम एतादृश अव्यवस्थायां जातायां तत्र स्पष्टीकरणं करोति, प्रत्युदाहरणञ्च अपि उपस्थापयति। किं दिङ्नामानीति। पश्यन्तु मूले दिङ्नामान्यन्तरालेति प्रतिपदोक्तस्य दिक् समासस्य ग्रहणात् न इह। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणं। समीचीनं। यत्र साक्षात् सूत्रे उक्तमेव, नामग्राहं यत्र समासविधानं कृतं तत् प्रतिपदोक्तं। यत्तथा न सामान्येन उक्तं, नामग्राहं समासविधानं यत्र न कृतं, नामग्राहं नाम गृहीत्वा, तत्तु लाक्षणिकम्। अतः दिङ्नामान्यन्तराले तत्र साक्षात् दिक्शब्दः पठितः,
अनेकमन्यपदार्थे इत्यत्र साक्षात् दिक्शब्दः न पठितः। अतः दिङ्नामान्यन्तराले इति प्रतिपदोक्तसमासः भवति। अनेकमन्यपदार्थे इति लाक्षणिकः समासः भवति। अतः प्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति परिभाषा असकृतस्माभिः श्रुता। तया परिभाषया प्रकृते विकल्पेन सर्वनामसंज्ञार्थं दिङ्नामान्यन्तराले इत्यनेन सूत्रेण यः समासः विहितः स एव समासः भवतु। नाम तस्मिन् समासे एव सर्वनामसंज्ञायाः विकल्पः भवतु। यस्तु अनेकमन्यपदार्थे इत्यनेन बहुव्रीहिः विहितः स्यातां तत्र दिग्वाचकौ शब्दौ उत्तरापूर्वा च, तथापि समासविधायकं यत् सूत्रं तत्र दिक्शब्दग्रहणाभावे तस्य प्रतिपदोक्तत्वाभावात् लाक्षणिकत्वाच्च सर्वनामसंज्ञायाः विकल्पार्थं ग्रहणं कर्तुं नैव शक्यते। तत्र तु बहुव्रीहिः अस्ति इति कृत्वा संज्ञोपसर्जनी भूतास्तु न सर्वादयः इति कृत्वा सर्वनामसंज्ञायाः सर्वात्मनैव निषेधो भवति। उत्तरपूर्वायै इत्येव रूपं व्यवह्रियते इति भावः। समीचीनम्। तदेव इत्यतः दिङ्नामानि इति अग्रे कथ्यते। दिङ्नामान्यन्तराले इति बहुव्रीहिः प्रतिपदोक्तः दिक्समासः। दिक्शब्दम् उच्चार्य विहितत्वात् तत्र दिक्शब्दः साक्षात् उच्चारितः, अतः प्रतिपदोक्तः सः समासः। कथयति न तु अनेकमन्यपदार्थ इति बहुव्रीहिरपि। बहुव्रीहिः इति तु प्रतिपदोक्तः समासः नास्ति। कुतः? तत्र दिक्शब्दः साक्षात् न पठितः। अतः तेन किं ततः किं कथयति ततश्च लक्षणप्रतिपदोक्तपरिभाषया न तस्य ग्रहणम् इति भावः। अत्र सर्वनामतायाः विकल्पार्थं लक्षणप्रतिपदोक्तपरिभाषायाः उपस्थित्या तस्य नाम अनेकमन्यपदार्थ इत्यनेन विहितस्य समासस्य ग्रहणं न भवति इति भावः। समीचीनम्। अग्रे कथयति योत्तरेति मूले पश्यन्तु। योत्तरा सा पूर्वा यस्याः उन्मुग्धायाः तस्यै उत्तरपूर्वायै उन्मुग्धायाः नाम भ्रान्तायाः दिग्भ्रान्तायाः इत्यर्थः। कथयति उत्तराशब्दस्य पूर्वाशब्दस्य च सामानाधिकरण्यं द्योतयितुं यत्तच्छब्दौ नाम अनेकमन्यपदार्थे अत्र नाम अनेकं सुबन्तम् अन्यपदार्थे समस्यते सः बहुव्रीहिः समासः भवति इत्युच्यते। परन्तु तत्र सामानाधिकरण्यं पूर्वोत्तरपदेषु अपेक्षितं भवति, तदैव बहुव्रीहिः भवति। अतः अत्र सामानाधिकरण्यमेव वर्तते। या उत्तरा सा पूर्वा इति ज्ञापना एव या इति यच्छब्दस्य प्रयोगः कृतः, सा इति च तच्छब्दस्य प्रयोगः कृतः इति भावः। या इति यच्छब्दस्य स्त्रियां प्रयोगः, सा इति तच्छब्दस्य स्त्रियां प्रयोगः इति भावः। समीचीनम्। अग्रे कथयति सामानाधिकरण्याभावे अनेकमन्यपदार्थ इति बहुव्रीहेरसम्भवात्। यदि सामानाधिकरण्यं न स्यात् तर्हि बहुव्रीहिरपि तत्र न स्यात्। समीचीनम्। अग्रे कथयति बहुव्रीहिः समानाधिकरणानां वक्तव्यः इति वचनात्। एवं भाष्ये वचनं स्यात्। अतः अपि च सिद्धान्ततया अपि प्रतिपाद्यते। स च सिद्धान्तः सप्रमाणं सयुक्ति अस्माभिः बहुव्रीहिः समासारम्भे तत्र शेषो बहुव्रीहिः इति सूत्रपठनवेलायां ज्ञास्यते। समीचीनम्। ततः अग्रे कथयति उन्मुग्धायाः इति मूले उक्तं खलु उन्मुग्धायाः इति कथयति तेन पूर्वोत्तरयोर्विरोधात् कथं सामानाधिकरण्यम् इति शङ्का निरस्ता। पूर्व इति भिन्नम् उत्तर इति च भिन्नं, तर्हि कथं सामानाधिकरण्यम् इति चेत् भोः अत्र तु अन्यपदार्थप्राधान्यं वर्तते। अत्र या उत्तरा वस्तुतः अस्ति सा एव पूर्वा जाता वर्तते अस्याः कृते।
अतः एतादृशभ्रमार्थं पुरस्कृत्य अत्र सामानाधिकरण्यम् उत्पादितं वर्तते इति भावः। समीचीनम्। अतः सामानाधिकरण्यं नास्ति इति एतादृशी शङ्का एव निरस्ता भवति। नाम सामानाधिकरण्यमत्र वर्तते एव, नाम अनेकमन्यपदार्थे इत्यनेन बहुव्रीहिसमासः अत्र भवत्येव इति भावः। सम्यक्। अग्रे कथयति, ननु विभाषादिक्समासे इत्येव अस्तु। एवं खलु, दिक्समासः गृह्यमाणः वर्तते। तत्र बहुव्रीहौ इत्यस्य अपेक्षा का? प्रथमाध्यायस्य प्रथमपादस्य 28 सूत्रं भवति। एवं खलु, तदेव कथयति, बहुव्रीहिग्रहणं न कर्तव्यं। किमर्थं बहुव्रीहि इति ग्रहणमत्र क्रियमाणं वर्तते? कथयति, प्रतिपदोक्तत्वेन दिङ्नामान्यन्तराले इति बहुव्रीहेः एव ग्रहणसिद्धेः। एवं खलु, दिङ्नामान्यन्तराले इति बहुव्रीहेः एव अत्र ग्रहणं भविष्यति खलु। यतः साक्षात् तत्र दिक्शब्दः उक्तः एव वर्तते। तथा दिक्समासः एव अत्र नाम दिक्समासग्रहणेन एव अत्र बहुव्रीहेः अथवा दिङ्नामान्यन्तराले इत्यनेन विहितस्य सूत्रस्य एव ग्रहणमत्र भविष्यति। एवं खलु। तर्हि तदेव कथयति, इति बहुव्रीहेः एव ग्रहणात् ग्रहणसिद्धेः इत्यतः किमाह बहुव्रीहिग्रहणं स्पष्टार्थं मूले उक्तं बहुव्रीहिग्रहणमत्र स्पष्टतार्थं वर्तते इति भावः। सम्यक्। परन्तु यदि बहुव्रीहिग्रहणं न स्यात्, स्पष्टतार्थमिति उक्तं ग्रन्थकारेण, परन्तु तत्र दिक्सङ्ख्ये संज्ञायाम् इत्युच्यते। एवं खलु, तस्य तेन विहितस्य तत्पुरुषस्य ग्रहणं भवेद् वा न वा इति चेत् न भवति। कुतः? संज्ञाशब्दानां तु सर्वात्मना एव संज्ञोपसर्जनीभूतासु न सर्वादयः इत्येव उच्यते। एवं खलु, तर्हि तेषां तु सर्वनामसंज्ञा एव न भवति। कुतः विकल्पः? अस्तु, निषेधः उक्तः चेत् कदाचित् विकल्पः स्यात् इति एतदर्थं दिक्समासं, नाम तत्पुरुषे यः दिक्समासः उक्तः, दिक्सङ्ख्यसंज्ञायां सप्तर्षिः अथवा तदेव तत्र पूर्वेषु कामशमी इत्यादिकम् उच्यते खलु, तस्य ग्रहणं भवतु इत्येतत् तत्र प्रयोजनाभावात्, तादृशप्रयोगाभावात् च तत्पुरुषः दिक्सङ्ख्यसंज्ञायाम् इति इत्यनेन विहितः दिक्समासः अत्र गृहीतुं न शक्यः। यदि विभाषादिक्समासे इति अपि उच्यते तर्हि तत्र दिङ्नामान्यान्तराले इत्येव अत्र समासविधायकं सूत्रं गृहीतं भवति। तथा चेत् बहुव्रीहौ इति सूत्रं तु इति पदग्रहणं तु प्रकृते स्पष्टतार्थमेव वर्तते, नान्यत् तस्य प्रयोजनम् इति ग्रन्थकारस्य अभिमतम्। समीचीनम्। ततः अग्रे कथयति, बाह्यायै इत्यर्थ इति व्याख्यातः यदुच्यते, मूले पश्यन्तु, अन्तरस्यै शालायै बाह्यायै इत्यर्थः। तत्र विभाषादिक्समासे बहुव्रीहौ इति सूत्रस्थः विषयस्तु सम्पन्नः। इदानीम् अन्यः कश्चन सर्वनामशब्दः अत्र व्याख्यायमानः वर्तते, यः च शब्दः अस्माभिः पूर्वमपि पठितः, अन्यतरशब्दः सर्वादिगणे भवति खलु। तर्हि तत्र अन्यतरशब्दः स्त्रियां टाबन्तः यदि शालायाः विशेषणं, तर्हि तत्र चतुर्थीविभक्तेः एकवचने अन्तरस्यै, नैव अन्यतरशब्दः न, क्षन्तव्यः अन्तरशब्दः, अन्तरं बहिर्योगोपसंयानयोः इत्यत्र खलु उच्यते। अतः अन्तरस्यै शालायै इति अन्तरा इति शब्दस्य विशेषः उच्यमानः वर्तते। सम्यक्।
कः अर्थः कः उक्तः? बाह्यायै इत्यर्थः। यतः तत्र उक्तं खलु अन्तरं बहिर्योगोपसंयानयोः। बहिर्योगार्थे उपसंयानार्थे च एव अन्तरशब्दस्य तत्र सर्वनामसंज्ञा भवति इति भावः। अतः अत्रापि तादृश अर्थद्वयमेव ग्राह्यं, बाह्यार्थो वा परिधानार्थो वा, यस्य विषये च पुल्लिङ्गे अस्माभिः पठितं सम्यक्। तत्र बाह्य अर्थः कुतः? तत्र कोशप्रामाण्यं ददाति, तत्रापि कोशप्रामाण्यम् अस्माभिः विचारितमासीत्। अन्तरं बहिर्योगसंयानयोः इति सूत्रप्रश्नवेलायां कथयति, अन्तरम् अवकाशावधिः अवकाशावधिपरिधानान्तर्धिभेदा तादर्थ्ये छिद्रात्मीय विना बहिः अवसरमध्ये अन्तरात्मनि च एतेषु अर्थेषु तत्र अन्तरशब्दः प्रयुज्यते। तत्र बाह्यार्थोऽपि वर्तते। तत्र च बहिर्योगोपसंयानयोः इति बहिर्योग उपसंयान इति अर्थद्वये एव तत्र सर्वनामसंज्ञा अन्यतर इति शब्दस्य भवति। तत्र टावन्तस्यापि सर्वनामसंज्ञा भवति लिङ्गविशिष्टपरिभाषया। अतः चतुर्थी एकवचने स्याडागमः भवत्येव, नाम सर्वा शब्दवद्रूपाणि इति भावः। कुतः इदमुक्तम् इति चेत् अन्तरशब्दः अन्यार्थे अपि उपयुज्यते। तत्र तु सर्वनामसंज्ञा न इति स्मारयितुं तदग्रे वक्ष्यते। व्याख्याता कथयति, अर्थान्तरपरत्वे तु सर्वनामत्वाभावात् अन्यः अर्थः यदि नाम तत्र बाह्यार्थः नास्ति, परिधानार्थः च वा यदि नास्ति, तर्हि तत्र अर्थान्तरपरत्वे तु सर्वनामत्वाभावः, नाम सर्वनामत्वस्य अभावात् न स्यात् इति भावः। किं न स्यात्? स्याडागमः न स्यात्। वस्तुतः तत्र न स्यात् इति भावः इति उक्तं खलु, तत्र स्याडिति भावः इति वक्तव्यं वस्तुतः वाक्यस्य सङ्गत्यर्थम् इति अहं चिन्तयामि। अन्यथा सर्वनामत्वाभावात् न स्यात् इति भावः, किं न स्यात् इति विवक्षा जायते खलु। अतः स्याटः प्रसङ्गः तत्र मूले उक्तं किं? मूले तत्र चतुर्थ्यन्तमेव रूपं दत्तम् अन्यतरस्यै, तत्र स्याटः प्रसङ्गः। यतः सर्वनामाश्रितः अयं स्याट्। अतः व्याख्यायाः एषा या पङ्क्तिः अस्ति सा परिष्करणीया इति मम भाति। लेखनदोषः। अर्थान्तरपरत्वे तु सर्वनामत्वाभावात् न स्यात् इति भावः। किं न स्यात् इति खलु विवक्षा जायते। अतः तत्र साक्षात् यस्य प्रसङ्गः अत्र आरब्धः वर्तते स एव खलु वक्तव्यः। न स्याड् इति भावः। समीचीनम्। अपि च स्याट् तु एकम् उदाहरणाय अत्र स्वीकृतम्। अन्यत्र अन्यानि सर्वनामकार्याणि यानि वर्तन्ते तेषां सर्वा इति शब्दवदेव अत्र प्रवृत्तिः कथनीया। समीचीनम्। तदेव नाम स्याडागमः न स्यात्। क्व न स्यात्? किञ्च तद् अर्थान्तरम् इति चेत् तत्र कथ्यते अपुरीतीत्युक्ते रितिः। मूले पश्यन्तु, अपुरि इति वाच्यम् इति खलु उक्तम्, इति खलु पठितम् अस्माभिः। अन्तरं बहिर्योगोपसंयानयोः इत्यत्र तत्र अन्तरायाम् अन्यत् अन्तरस्याम् इत्येवं रीत्या अपि विचारः कृतः आसीत्। तत्र उक्तम् अपुरीति इत्युक्तेर्नेः कथयति, अन्तरं बहिर्योगोपसंयानयोः इति गणसूत्रे इति शेषः तत्र उक्तम्। तत्र अन्तर इत्यस्य शब्दस्य नाम पुरः अर्थः यदा विवक्षितः भवति तदा सर्वनामसंज्ञा न भवति इति अस्माभिः तत्रैव किल पठितम्। एवं किल। अतः अन्तरायै नगर्यै, नगरी नाम पूः, पूर्वविशेषः। अतः तत्र अन्तरा इति पुरर्थे प्रयुज्यते इति कृत्वा तत्र सर्वनामसंज्ञा न भवति। सर्वनामसंज्ञा यदि न भवति तर्हि सर्वनामसंज्ञार्थितः स्याडागमः अपि न भवति, किन्तु याडागमः एव भवति, याडापः इत्यनेन। अतः अन्तरायै इति रूपं तत्र सिद्धं भवति। सम्यक्।
इति भावः। समीचीनम् इति एतावान् विशेषः अत्र वर्तते। एवमेव तत्र अन्यानि अपि उदाहरणानि द्रष्टुं शक्यन्ते। नाम विभाषादिक्समासे बहुव्रीहौ इत्यत्र एकमेव उदाहरणं दत्तं खलु, किम् उत्तरपूर्वायै नैव सत्यम्, उत्तरपूर्वस्यै उत्तरपूर्वायै अन्यानि अपि उदाहरणानि अत्र सम्भवन्ति। दक्षिण पूर्वायै दक्षिणपूर्वस्यै इति एतादृशाः अन्येपि प्रयोगाः तत्र साधयितुं शक्याः। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयं तत्र अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवं: विभाषा द्वितीया तृतीयाभ्याम् इत्यस्ति। सूत्रे प्रथमं पदं भवति विभाषा, समीचीनं। द्वितीयं पदं भवति द्वितीया तृतीयाभ्याम्। विभाषा इति प्रथमाविभक्तेः एकवचनान्तं भवति। द्वितीया तृतीयाभ्याम् इति पञ्चमीविभक्तेः द्विवचनान्तं भवति। तत्र द्वितीया च तृतीया च, द्वितीया तृतीये इतरेतरयोगद्वन्द्वः भवति। ताभ्यां द्वितीया तृतीयाभ्याम् एवं विग्रहः उच्यते। समीचीनं। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं। व्याख्याता कथयति। अङ्गाधिकारे एव इदं सूत्रम् अस्ति, तदपि अत्र द्रष्टव्यम्। अग्रे व्याख्याता आरभते, कथयति घेर्ङिति इत्यतः ङिति इत्यनुवर्तं षष्ठ्या विपरिणम्यते। तस्मात् ङिति इत्यस्य अनुवर्तनं भवति। अतः षष्ठ्या विपरिणामः तस्य भवति, नाम ङितः एवं रीत्या अत्र तस्य अनुवर्तनं भवति। अग्रे कथयति याडापः इत्यतः आपः इति सर्वनाम्नस्याड् ह्रस्वश्च इत्यतः स्याड् इति ह्रस्वश्च इति अनुवर्तते। सम्यक्। तदाह नाम ततः कथयति। किं कथयति? आभ्याम् इत्यादिना। समीचीनम्। तत्र सूत्रार्थः मूले अवलोकनीयः। किं कथयति? आभ्याम्, आभ्यां नाम काभ्यां? द्वितीया इति शब्दः, तृतीया इति च यः शब्दः आबन्तः ङितः स्यात् स्यात्, नाम ङितः यः कोऽपि ङे ङसि ङस् ङि एते ये ङितः वर्तन्ते तेषां स्याडागमः भवति। स्याडागमः स्यात्। आपश्च ह्रस्वः, आबन्तः यः वर्तते तस्य च ह्रस्वः भवति। आबन्ते आप यः वर्तते तस्य ह्रस्वः भवति। समीचीनं। किं कथयति व्याख्याता इति पश्यामः। इदमिति मूले उक्तम् इदं सूत्रं त्यक्तुं शक्यं। अस्य सूत्रस्य परित्यागः कर्तुं शक्यते। नाम इदं सूत्रं नास्ति चेदपि अत्र यानि उदाहरणानि उच्यमानानि सन्ति तेषां प्रकारान्तरेणापि सिद्धिः भवितुम् अर्हति इति कथयति अग्रे। विभाषा द्वितीया तृतीयाभ्याम् इति सूत्रं न कर्तव्यम् इत्यर्थः। नाम तत् सूत्रं न कर्तव्यं। कुतः इत्यतः किमर्थं तत् सूत्रं न कर्तव्यं तत्र कथयति। तीयस्य ङित्सूपसङ्ख्यानात् एवं खलु। तद् वार्तिकम् अस्माभिः पूर्वं पठितं। कथयति व्याख्याता विभाषाप्रकरणे नाम सर्वनामसंज्ञायाः विभाषाप्रकरणे इत्यर्थः। तीयप्रत्ययान्तस्य ङित्सु सर्वनामत्वोपसङ्ख्यानादिति अर्थः। नाम ङित्सु परेषु तीयप्रत्ययान्तस्य तत्र विकल्पेन सर्वनामसंज्ञा वक्तव्या इति द्वितीयाय द्वितीयस्मै इत्यादीनि रूपाणि साधितानि खलु। तद्वदत्रापि सेत्स्यति।
किमर्थम् एतत् सूत्रं कर्तव्यं? तेनैव खलु सिद्धिः भवति। परन्तु वार्तिकं तु सूत्रकारेण न खलु रचितं, तत्तु वार्तिककृता रचितम्। अतः सूत्रकारेण तु पृथक्तया इदं सूत्रं यद् कृतं तथा तु चारितार्थ्यम् अस्य वर्तते एव। वार्तिकस्य ज्ञातृभिः एतत् सूत्रं त्यक्तुं शक्यते इति भावः। नाम एतेन सूत्रेण कृतं कार्यं वार्तिकेनापि सिद्ध्यति इति अर्थः। सम्यक्। अग्रे कथयति, न च तीयस्य ङित्सूपसङ्ख्यानमेव त्यज्यतामिति वाच्यम्। कश्चन कथयेत् तीयस्य ङित्सु उपसङ्ख्यानम् इति वार्तिकमेव त्यजतु, सूत्रं गृह्णातु, तथा न कथयितुं शक्यते। कुतः? पुन्नपुंसकार्थं तस्य आवश्यकत्वात्। यतः एतेन सूत्रेण तु केवलद्वितीया इति शब्दस्य, केवलस्य द्वितीया इति शब्दस्य स्त्रीलिङ्गे विद्यमानस्य, अपि च तृतीया इति शब्दस्य स्त्रीलिङ्गे विद्यमानस्य च केवलस्य ङित्सु परतः विकल्पेन सर्वनामसंज्ञा उच्यमाना वर्तते। परन्तु ङित्सु परतः सर्वनामसंज्ञायाः विकल्पस्य अपेक्षा केवले स्त्रीलिङ्गे एव न खलु अस्ति, पुल्लिङ्गे अपि अपेक्षा अस्ति, नपुंसकलिङ्गे अपि अपेक्षा वर्तते। तत्रापि द्वितीयाय, द्वितीयस्मै इत्यादीनि रूपाणि अपेक्षितानि वर्तन्ते। अतः वार्तिकमेव ग्राह्यं। सूत्रं तु त्यज्यते चेदपि तेन वार्तिकेन स्त्रीलिङ्गे अपि लिङ्गविशिष्टपरिभाषया विकल्पेन ङित्सु परेषु सर्वनामसंज्ञा भविष्यति, क्लेशः नास्ति इति भावः। सम्यक्। ततः उदाहरणानि पश्यन्तु। मूले द्वितीयस्मै, द्वितीयस्यै, द्वितीयायै नाम सर्वनामसंज्ञापक्षे स्याडागमः भवति। सर्वस्यै इति साधितं तद्वत् द्वितीयस्यै। सर्वनामसंज्ञाभावापक्षे ङे इत्यस्य याडागमः भवति, याडापः द्वितीयायै इति रूपं सिद्धं भवति। यथा रमायै इति रूपं साधितं तद्वत्। पञ्चम्यां षष्ठ्यां च एकवचने द्वितीयस्याः द्वितीयायाः सर्वस्याः रमायाः इतिवत् रूपद्वयं सेत्स्यति। एवं खलु। पुनः द्वितीयस्याः द्वितीयायाः अर्थात् षष्ठीविभक्तेः एकवचनमिदम् इत्यर्थः। अग्रे कथयति, द्वितीयस्यां द्वितीयायां सप्तमीविभक्तेः एकवचने द्वितीयस्यां, यथा सर्वस्याम् इति साधितं तद्वत् द्वितीयस्यां। सम्यक् स्याडागमः भवति। यत्र सर्वनामसंज्ञा नास्ति तत्र याडेव। अतः द्वितीयायाम् इति रूपं च तत्र भवति रमायाम् इति वदिति भावः। अग्रे कथयति, शेषं रमावत् नाम एतानि ङित् स्थलानि विहाय अन्यानि सर्वाणि अपि रूपाणि प्रथमाविभक्तेः सप्तमी बहुवचनान्तानि, प्रथमाविभक्तेः आरभ्य सप्तमीविभक्तेः बहुवचनं यावत् अन्यानि सर्वाणि अपि तानि रूपाणि सप्तम्यन्तानि क्षन्तव्यः रमाशब्दवदेव भवन्ति इति भावः। एवं खलु। एवं तृतीया तीयप्रत्ययान्तः अपि पठितः खलु सूत्रे, तृतीया तस्यापि विकल्पेन तत्र तृतीयस्यै, तृतीयायै, तृतीयस्याः, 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 तृतीयायाः। एवं खलु। नैव तृतीयस्याः, पञ्चमीं पुनः वदामि, तृतीयस्याः, तृतीयायाः, षष्ठी तृतीयस्याः, तृतीयायाः, सप्तम्यां तृतीयस्यां, तृतीयायाम् इत्येवं रीत्या रूपाणि अवगन्तव्यानि इति भावः। समीचीनम्। अग्रे किं कथयति व्याख्याता इति पश्यामः। अम्बार्थेति मूले किमुच्यते तदपि पश्यामः। कथयति, अम्बार्थनद्योर्ह्रस्वः इति स्मारितम्। नाम सर्वनामशब्दानां विषये तु उक्तः विशेषः। इदानीम् अन्यान् आकारान्तान् शब्दान् कथयन् अस्ति। अम्बा इति शब्दः कश्चन आकारान्तः, तद्विषये विशेषं कथयति। व्याख्यातमिदं पुंसीदन्ताधिकारे नाम पुंसि नाम पुल्लिङ्गप्रकरणे, अजन्तपुल्लिङ्गप्रकरणे तत्रापि इकारान्तेषु शब्देषु इकारान्तानां शब्दानाम् इकारान्तपुल्लिङ्गशब्दानां व्याख्यानावसरे अम्बार्थनद्योर्ह्रस्वः इति सूत्रं व्याख्यातम् इति भावः। अग्रे कथयति, तत्र नदीविषये उदाहृतम्।
तत्र नदीविषये उदाहरणं नदीसंज्ञकशब्दविषये उदाहृतं बहुशय्यसि इत्यादि प्रायः। सम्यक्। अम्बार्थान् उदाहरति नाम अम्बार्थनद्योर्ह्रस्वः इत्यत्र नदीसंज्ञकानां तत्र ह्रस्वः भवति इत्युक्तं सम्बोधने। इदानीम् अम्बार्थानां यथा प्रकरणानुरोधम् अत्र आगत्य उदाहरणं प्रस्तौति। सम्यक्। हे अम्ब, अम्बा, अम्बाशब्दः अम्बार्थकः एव। अम्बार्थकाः अपि अत्र गृह्यन्ते, अम्बाशब्दः स्वयमपि अत्र गृह्यते व्याख्यानात्। समीचीनम्। अतः अम्बा इत्यस्य ह्रस्वे हे रमे इतिवत् न भवति, एवं खलु, एवं किल। परन्तु प्रकृते तत्र हे रमे इत्यत्र तु सम्बुद्धौ च इत्यनेन एत्वं विहितं, तस्य अत्र प्रवृत्तिः न भवति। परन्तु अत्र तु ह्रस्वः भवति, अम्बार्थनद्योर्ह्रस्वः इत्यनेन ह्रस्वः भवति। हे अम्ब, ततः ह्रस्वनद्यापो नुट् इति क्षन्तव्यः। एङ् ह्रस्वः सम्बुद्धेः इत्यनेन सोर्लोपः भवति, हे अम्ब इति तत्र सम्बोधने रूपं सिद्धं भवति। समीचीनम्। अग्रे कथयति शेषं रमावत्। नैव एतत् सत्यं सम्यक् सम्यक्। मूले अपि उक्तं खलु शेषं रमावत्, तत्र बुद्धिः गता आसीत्। अम्बाशब्दविषये कथयति नाम सम्बोधने एव व्यत्यासः। अन्यानि सर्वाणि रूपाणि अपि रमाशब्दवदेव अत्रापि सेत्स्यन्ति इति भावः। तत्र अग्रे अम्बार्थकौ द्वौ शब्दौ इतोपि गृहीतौ वर्तेते। सम्यक्। अग्रे गच्छति हे अक्का। अक्का इति शब्दः दक्षिणभारतीयभाषासु अक्का शब्दः वस्तुतः ज्येष्ठायै अग्रजायै व्यवह्रियते। कन्नड, तमिळ, तेलुगु इत्यादिषु, केरळेषु नैव, कन्नडे तेलुगौ च, आन्ध्रभाषायां कन्नडभाषायां च। अत्र तु संस्कृते तावत् अक्का इति शब्दः अम्बार्थे प्रयुज्यते। हे अक्का इति। तर्हि अम्बार्थकः अयं शब्दः अत्रापि अम्बार्थनद्योर्ह्रस्वः इत्यनेन ह्रस्वः भवति इति भावः। एवमेव अल्ला, अल्ला इति शब्दः अपि अम्बार्थकः एव अस्ति, मातुः कृते एव उपयुज्यते। समीचीनम्। अतः तस्यापि ह्रस्वः भवति। अन्यानि सर्वाणि रूपाणि रमावत्। सम्यक्। अग्रे अत्र किञ्चन वार्तिकमुच्यमानं वर्तते। तत्र तस्य वार्तिकस्य आरम्भार्थं कानिचन वाक्यानि कथयन्नस्ति व्याख्यातः। कथयति अत्र भाष्ये डलकवतीनां प्रतिषेधो वक्तव्यः। हे अम्बाडे, हे अम्बाले, हे अम्बिके इति उक्तं भाष्ये। कथयति तदिदं वार्तिकं न कर्तव्यम् इत्युक्त्वा द्व्यच्कस्य एव अम्बार्थस्य ह्रस्वः इति स्थितम्। नाम तत्र हे अम्ब, हे अम्बाडे, हे अम्बाले, हे अम्बिके इत्यादीनि रूपाणि साध्यन्ते। तेषु ह्रस्वः न भवति। तत्र सम्बुद्धौ च इत्यनेन तेन सूत्रेण एव तत्र एकारः एव अन्ते भवति। अम्बाडा, अम्बाला, अम्बिका इति शब्दत्रयं वर्तते। सम्यक्। अम्बार्थे एव प्रयुज्यते। तत्र च ह्रस्वः न भवति, यतः तत्र अम्बार्थकाः ते शब्दाः सत्यम् अङ्गीक्रियते, परन्तु तथापि ह्रस्वः न भवति। तत्र सम्बुद्धौ च इत्यनेन एत्वमेव भवति। हे अम्बे, हे अम्बाले, हे अम्बिके इत्येव भवति। एवं खलु। तर्हि भाष्ये किमुक्तं डलकवतीनां प्रतिषेधो वक्तव्यः। एतत् वार्तिकमादौ अवगन्तव्यं। डश्च लश्च कश्च डलकाः आसाम्
अथवा अस्य आसु वर्तन्ते इति डलकवत्यः तासां डलकवतीनाम् अर्थात् तादृश अम्बार्थाः शब्दाः ये वर्तन्ते, ये डलकैः न डकारेण लकारेण ककारेण च युक्ताः वर्तन्ते, तेषां ह्रस्वस्य प्रतिषेधः वक्तव्यः इति तत्र भाष्ये उच्यते। सम्यक्। अपि च हे अम्बाडे, हे अम्बाले, हे अम्बिके इति हे रमे इति वदेव रूपाणि तत्र उक्तानि वर्तन्ते। ततः इति उक्त्वा तदनन्तरं भाष्ये किम् उक्तं, तदिदं वार्तिकं न कर्तव्यं, नाम अस्य वार्तिकस्य अपेक्षा नास्ति इति भाष्ये एव उक्तम् इत्युक्त्वा, नाम इदं वार्तिकमेव न कर्तव्यम् इति कथयित्वा किं कर्तव्यं तर्हि, द्व्यच्कस्य अम्बार्थस्य ह्रस्वः इति स्थितम्। नाम द्व्यच्कः यः शब्दः वर्तते अम्बार्थः, एवं किल, तत्र किमुक्तं, द्व्यच्कस्य एव निषेधः, नाम इत्युक्त्वा किं वक्तव्यं चेत् एतद् वचनम् अवगच्छन्तु, द्व्यच्कस्य एव अम्बार्थस्य ह्रस्वः, नाम ह्रस्वः तस्य एव कर्तव्यः अम्बार्थस्य शब्दस्य यः द्व्यच्कः वर्तते, यथा अम्ब द्व्यच्कः अस्ति, अचद्वयमेव तत्र वर्तते, अक्क अल्ल इति स्थितम्। अग्रे कथयति, यथा श्रुतवार्तिके तु, नाम वार्तिकं कथं वर्तते, डलकवतीनां प्रतिषेधो वक्तव्यः इति यथा तत्र वार्तिकं श्रुतं वर्तते तदेव यदि गृह्णीमः तर्हि तु हे अल्ल इत्यत्र अव्याप्तिः स्यात्। नाम हे अल्ल इत्यादिषु अपि तत्र ह्रस्वस्य निषेधः प्रवर्तेत, एवं खलु। नाम ह्रस्वस्य अव्याप्तिः स्यात्, ह्रस्वः न प्रवर्तेत इति तदाशयः। तदत्र फलितमाह, नाम तत्र भाष्ये यः सिद्धान्तः वार्तिकस्य निषेधपूर्वकः साधितः वर्तते, सः कः सिद्धान्तः लब्धः वर्तते, तस्य फलितम् अग्रे अधुना कथयन् अस्ति। तद्वर्तते एवम्, असंयुक्ता ये डलकाः तद्वतां ह्रस्वो न इति। नाम असंयुक्ताः प्रथमान्तं पदं ये, प्रथमा बहुवचनान्तं यत् शब्दस्य, डलकाः डश्च लश्च कश्च डलकाः इतरेतरयोगद्वन्द्वः, तद्वतां तद् अस्य अस्ति अथवा तद् येषाम् अस्ति अथवा तद् येषु वर्तते, तद्वन्तः तेषां तद्वतां ह्रस्वः न भवति इति भावः। तेन पश्यन्तु, असंयुक्ताः नाम संयोगरहिताः, न विद्यते संयोगः येषां, यथा अम्बाडा, अत्र डकारे डकारः संयोगापन्नः नास्ति, नाम तत्र संयोगः नास्ति, असंयुक्तः डकारः सः। अम्बाला इत्यत्रापि असंयुक्तः लकारः, अम्बिका इत्यत्रापि असंयुक्तः ककारः, अतः एतेषां ह्रस्वः न भवति। आम्, संयुक्ताः तु ये वर्तन्ते, यथा अक्क, अत्र ककारः ककारद्वयं वर्तते, तयोः संयोगः वर्तते, अल्ल अक्का इति भवति वस्तुतः आकारान्ततया, अल्ला अत्रापि लकारः तत्र एकं व्यञ्जनम् अपरः लकारः च तत्र वर्तते, अपरं व्यञ्जनं, तयोः संयोगः वर्तते, अतः संयोगवत्वं तस्य शब्दस्य वर्तते इति कृत्वा तत्र तु ह्रस्वः भवत्येव। परन्तु असंयुक्ताः यत्र डलकाः वर्तन्ते, ड इत्यस्य उदाहरणम् अम्बाडा, ल इत्यस्य उदाहरणम् अम्बाला, क इत्यस्य उदाहरणम् अम्बिका, तत्र तु ह्रस्वः न भवति, तत्र तु सम्बुद्धौ च इत्यनेन एत्वम् एव भवति। अतः हे अम्बाडे, हे अम्बाले, हे अम्बिके इत्यादीनि रूपाणि तत्र सिद्ध्यन्ति इति भावः। समीचीनं। ततः अग्रे कथयति व्याख्याता, द्व्यच्कानाम् अम्बार्थानां ह्रस्वः, एवं खलु, नाम अम्बार्थाः ये सन्ति द्व्यच्काः, तेषां ह्रस्वः इति अस्य आङ्गत्वात् तदन्तविधिः, अङ्गाधिकारे इदं पठ्यते, अतः
पदाङ्गाधिकारे तस्य च तदन्तस्य च इति नियमात् तदन्तविधिः यत्र भवति कथयति। अतः जगदम्ब इत्यत्र द्व्यचकाम्ब द्व्यचकाम्बान्तत्वात् भवति ह्रस्वः। हे जगदम्ब, तत्र द्व्यचकान्तः कः शब्दः? अम्ब। द्व्यचकः यः अम्ब, तदन्तः कः शब्दः? जगदम्ब इति। जगतः अम्बा जगदम्बा, तस्याः ह्रस्वे तत्र जगदम्ब इति उदाहरणमपि सिद्ध्यति। पदाङ्गाधिकारे तस्य दन्तस्य च इति परिभाषायाः उपस्थित्या। सा च परिभाषा अस्माभिः पूर्वं पठिता एव वर्तते। तत्र जरायाः जरसन्न्यजरस्यामिति मूले एव एषा परिभाषा दृष्टा आसीत्। समीचीनम्। इति अम्बार्थानां कश्चन विशेषः उक्तः। अधुना आकारान्तस्त्रीलिङ्गशब्दानां शब्देषु कश्चन विशेषः इतोपि वर्तते। अतः तं विशेषं कथयन् अधुना अग्रे कथयति। किं पश्यन्तु। जरा मूले पश्यन्तु, व्याख्याता कथयति जरेति, मूले जरा इत्युक्तं। सम्यक्। कथम् अयं शब्दः सिद्ध्यति? आकारान्तः एव प्रथमाविभक्तेः एकवचने जरा इत्येव रूपं भवति। सम्यक्। तत्र कथयति जृषवयोहानौ इति कश्चन धातुः वयसः हान्यर्थे, वयोहान्यर्थे जृष इति धातुः उपयुज्यते। तस्य जृ इति तत्र अवशिष्यते। एवं खलु। ततः तत्र अग्रे कथयति षिद्भिदादिभ्यः इत्यं। षिद्भिदादिभ्यः अङ् इत्यनेन अङ् प्रत्ययः भवति, कृत् प्रत्ययः सः। सम्यक्। जृ अ, समीचीनं। जृ अ इत्यवस्थायां ऋदृशोङिणः इत्यनेन सूत्रेण जृ इत्यत्र यः ऋ इति वर्णः वर्तते तस्य स्थाने गुणः भवति। समीचीनं। सः च गुणवर्णः अ इति भवति। समीचीनं। स च रपरसन् ओरण् इति सूत्रेण तत्र रपरसन् प्रवर्तते। अतः कथयति व्याख्याता रपरत्वं। का स्थितिः जाता? जर् अ जरा इति अकारान्तः शब्दः सिद्धः। अङ् प्रत्ययः कृत् प्रत्ययः, अतः कृतद्धितसमासाश्च इत्यनेन तस्य प्रातिपदिकसंज्ञा अपि भवति। सम्यक्। कथयति अदन्तत्वात् टाप्। तस्य जरा इत्यस्य अदन्तत्वं वर्तते, अतः तत्र टाप् प्रत्ययः स्त्रीत्वविवक्षायां भवति। जरा। सम्यक्। सवर्णदीर्घे सति जरा इति भवति। तदनन्तरं सुः, प्रथमाविभक्तेः एकवचने सुप्रत्ययः भवति। हल्ङ्यादिना सुलोपः इति भावः। हल्ङ्याभ्यो दीर्घात् सुदिस्य वृतं हल् इत्यनेन सोः लोपः एव भवति। अतः यथा रमा इति तद्वत् जरा इति रूपं सिद्ध्यति इति भावः। सम्यक्। इति प्रथमाविभक्तेः एकवचनान्तम् इदं रूपं सिद्धम्। किमर्थं? कः विशेषः? ईषद् व्युत्पत्तिः एव खलु दृष्टा। अङ् प्रत्ययः भवति एवं रीत्या। अन्यथा रमाशब्दः नाम स्त्रीलिङ्गप्रकरणे अस्मिन् रमाशब्दः यथा साधितः तद्वत् तथैव खलु अत्रापि आवन्तात् सुप्रत्ययः तस्य लोपे सति जरा इति शब्दः साधितः। कुतः अयं शब्दः अत्र उक्तः इति चेत् प्रथमाविभक्तेः एकवचने विशेषः न स्यात्, अन्यत्र विशेषः वर्तते। स च विशेषः कश्चन पूर्वम् अस्माभिः पठितः अपि वर्तते। जरायाः जरसन्न्यजरस्याम् इत्यत्र निरजरिति शब्दपठनवेलायां तत्सम्बद्धः एव विशेषः अत्र पुनः अस्माभिः श्रोष्यते। तस्य स्मरणं करिष्यते। ततः परम् अत्र महत् अनुसन्धानम् अग्रे, अनुसन्धानात्मकं कार्यम् अग्रे ग्रन्थकारस्य अस्माभिः अवगन्तव्यं वर्तते। सैद्धान्तिकं च कार्यं। समीचीनम्। अग्रे कथयति जरसौ जरसा विधि। व्याख्याता कथयति जरसा विधि। तत्र प्रथमाविभक्तेः द्विवचनस्य जरसौ इति खलु उदाहरणं दत्तम्। अतः तत्र कथयन्नस्ति
तत्र व्याख्याता कथयति जराया जरसन्न्यजरस्याम् इति अजादौ जरसादेशः इति भावः इति। अजादि परतः अजादिविभक्तौ परतः विकल्पेन जरसादेशः भवति इति खलु पूर्वं पठितम् अस्माभिः। अतः जरा औ इत्यवस्थायां जरा इति शब्दस्य स्थाने जरायाः जरसन्न्यजरस्याम् इत्यनेन सूत्रेण जरसु इति आदेशः भवति। सम्यक्। तस्मात् जरस् औ इति रूपं तत्र सिद्धं भवति। समीचीनं। जरसादेशपक्षे जरसौ इति रूपं, जरसादेशाभावपक्षे तु रमे इतिवत् जरे इति रूपम् अपि भवति। तदपि अग्रे वक्ष्यति व्याख्याता ग्रन्थकारः च। ततः अग्रे किं कथयति व्याख्याता तत् सकृत् पश्यामः। किं कथयति चेत् ननु इत्यतः पश्यन्तु। ननु शीभावे कृते एवं खलु अस्माभिः तत्र शीभावः केन सूत्रेण पठितः औङ् आपः इत्यनेन। प्रथममेव सूत्रम् अस्मिन् प्रकरणे आसीत्। आबन्तात् आबन्तात् अङ्गात् परस्य औङः शी स्यात् इत्युच्यते। समीचीनं। सप्तमाध्यायस्य प्रथमपादस्य 18 च तत्सूत्रं भवति। समीचीनं। कथयति शीभावे कृते सति आबन्तसन्निपातम् उपजीव्य तत्र शीभावः शी इति नाम औङः स्थाने शी इति आदेशः भवति। सः तत्र आबन्तात् परतः औङः स्थाने भवति। एवं खलु नाम आबन्तम् अङ्गं तस्य कृते अपेक्षितं, ततः परमेव औङः स्थाने शी इति भवति, शी इति आदेशो भवति। समीचीनं। कथयति शीभावे कृते आबन्तं सन्निपातम् उपजीव्य नाम आबन्तं सन्निपातम् आदाय यः शी इति आदेशः उत्पन्नः भवति। कथयति प्रवृत्तस्य तस्य कस्य शी इति भावस्य शी इति आदेशस्य सन्निपातपरिभाषया सन्निपातलक्षणो विधिनिमित्तं तद्विघातस्य आबन्तत्वविघातक जरसादेशनिमित्तत्व असम्भवेन। एवं खलु आबन्तत्वस्य विघातकः यः जरसादेशः वर्तते तस्य कृते अनिमित्तः भवति। कः एषः शी। एवं खलु कथयति जरसा निमित्तत्वासम्भवेन जरसादेशाभावे नाम जरसादेशः तर्हि न स्यात्। आदुगुणे कृते जरे इत्येव स्यात्, जरे इत्येव प्रयोगः स्यात्। समीचीनम्। इत्यत आह किमाह शीभावात् परत्वात् जरसु इति। नाम प्रकृते भोः अत्र शीभाव एव न भवति। आदौ अत्र शीभावः भवति नाम शी इति आदेशः भवति औङः स्थाने। तदनन्तरम् अत्र जरसादेशः भवति इति नास्ति भोः। तथा चेत् जरसी इति रूपं स्यात्। रूपं तु किं जरसौ इति साधितं वर्तते। तत्र किमुच्यते किं तत्र उक्तम् इति चेत् परत्वात् जरस शीभावात् परत्वात् जरस। एवं खलु तत्र औङ् आपः इति तु सूत्रम् अस्माभिः दृष्टम् 18 सप्तमाध्यायस्य प्रथमपादस्य 18 सूत्रं वर्तते। जरायाः जरसन्न्यतरस्याम् इति तु द्वितीयपादे 100-100तमं सूत्रं वर्तते। तस्य तु परत्वं वर्तते। समीचीनम्। अतः प्रकृते शीभावं प्रबाध्य जरसादेशः प्रवर्तते इति भावः। शीभावात् परत्वात् जरस् इति। जरसी कृते तु आबभावान् शीभावः इति भावः। यदि जरसादेशः आदौ प्रवृत्तः तर्हि आबन्तत्वं तस्य न भवति। एवं खलु जरा इति न भवति तर्हि तु जरस् इति अस्ति। जरस् इत्यस्य तु सकारान्तत्वं वर्तते, तस्य आबन्तत्वं नास्ति। आबन्तत्वं नास्ति इति कृत्वा शीभावः न भवति।
अतः जरसादेशपक्षे जरसौ इत्येव रूपं, जरसादेशाभावपक्षे जरेति रूपं सत्यं। सम्यक्। एतावान् विशेषः अत्र उक्तः। इतः अग्रे वयम् अग्रिमपाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तस्त्रीलिङ्गप्रकरणस्यास्य तृतीयः पाठः एषः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।